पुरुषसूक्तम्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलाम् पुरुष एवेदकम् सर्वम् यद्भूतम् यश्च भव्यम् उतामृतत्वस्येशानः यदन्येनातिरोहति। एतावानस्य महिमा अथोऽध्यायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादो द्वौदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामते शासनानसने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्महिध्मः शरद्धभिः सप्तास्यासन्परिधयः त्रिसप्त समिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषधाज्यम् वसोगस्ताहुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः त्रिशः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः तावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् यदतुः कथिता व्यकल्पयन् मुखम् किमस्य गौ बाहू काभूरोपादावुच्छेते ब्राह्मणस्य मुखमासीत् बाहोराजन्यकृतः ओरो तदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षा श्रेष्णोद्यौः समवर्तत पद्भ्याम्बोभिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तो आदित्यवर्णम् तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यथास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागम् महिमानः शतन्ते यत्र पूर्वे साध्याः सन्ति देवाः। ॐ नमो भगवते वासुदेवाय। अभ्यः सम्बोध पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि। तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तो आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय। प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनाम् पदमिच्छन्ति भेदसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः। नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे प्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपा अश्विनौ व्यातो इष्टम् मनिषाणा अमम् मनिषाणा सर्वम् मनिषाणा। नारायणसूक्तम्। सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान् नित्यम् विश्वम् नारायणगम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति परिम् विश्वस्यात्मेश्वरकम् शाश्वतकम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपरो ध्याता ध्यानम् नारायणः परः यश्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्जगत् सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगम् समुद्रेऽन्तम् विश्वशम्भुव पद्मकोशप्रतीकाशकम् हृदयम् चाप्यधोमुखम् अथो निष्ट्या विदस्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलम् भाति विश्वस्यायतनम् महते सन्ततकम् शिलाभिस्तुलम् वत्याकोशसन्निभा तस्यान्ते सुशिरकम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठिता तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतोमुखः सोऽग्रभुक्विपदम् तिष्ठन्नाहारमजरः कविः तिर्यरोध्वमधशायीरश्मयः सस्य सन्तता सन्तापयति सन्देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अनीयोऽध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्युल्लेखेव भास्वरा नीवारशोकवर्तन्वी पीताभास्यत्यनोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिः सोऽक्षरः परमस्वराट् ऋतकम् सत्यम् परम् ब्रह्म पुरुषम् गृह्णपिङ्गला ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानामेव सिन्धुम् दुरिताद्यग्निः तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा। पोश्च पृथ्वे बहुला न उर्वे भवातोकायतनयाय संयोः। विश्वानि नो दुर्गः जातवेदस्यन्धं न नावादुरितादिपर्षे। अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यभिजातनूनाम्। ऋतनाचिदगुं सहमानमुग्रमग्निगं भवेम परमासधस्तात्। स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः। प्रत्नोषि गमेढ्यो अध्वरेषु सनाश्च होतानव्यश्च सक्षि। स्वाञ्चाग्ने तनुवं विप्रयस्वास्त्वभ्यम् च सौभगमायदश्व। गोभिर्दुष्टमगिजो निषिक्तम् तवेन्द्रविष्णोरनुसञ्चरेम। नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोक इह मादयन्ताम्। कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्।